अथ प्रयागाष्टकम्। श्रीगणेशाय नमः। श्रीप्रयागाय नमः। मुनयः ऊचुः। सुरमुनिदितिजेन्द्रैः सेव्यते योस्ततन्द्रैर्गुरुतरदुरितानां का कथा मानवानां। स भुवि सुकृतकर्तुर्वाञ्छिता वाप्तिहेतुर्जयति विजितयागस्तीर्थराजः प्रयागः। श्रुतिः प्रमाणं स्मृतयः प्रमाणं पुराणमप्यत्र परं प्रमाणं। यत्रास्ति गंगा जमुना प्रमाणं स तीर्थराजो जयति प्रयागः। न यत्र योगाचरणप्रतीक्षा न यत्र यज्ञेष्टिविशिष्टदीक्षा न तारकज्ञानगुरोरपेक्षा स तीर्थराजो जयति प्रयागः। चिरं निवासं न समीक्षते यो ह्युदारचित्तः प्रददाति चक्रमाय कल्पितार्थांश्च ददाति पुंसः स तीर्थराजो जयति प्रयागः। यत्राप्लुतानां न यमो नियन्ता यत्रास्थितानां सुगतिप्रदाता यत्राश्रितानामृतप्रदाता स तीर्थराजो जयति प्रयागः। पूर्यः सप्त प्रसिद्धाः प्रतिवचनकरीस्तीर्थराजस्य नार्यो नेकह्यान्मुक्तिदाने भवति च सगुणाकाशते ब्रह्म यस्यां। सेयं राज्ञी प्रधाना प्रियवचनकरी मुक्तिदानेन युक्ता येन ब्रह्माण्डमध्ये सजयति स्तरां तीर्थराजप्रयागः। तीर्थावली यस्य तु कष्टभागे दानावली वल्गतिपादमूले व्रतावली दक्षिणपादमूले स तीर्थराजो जयति प्रयागः। आज्ञापि यज्ञाः प्रभवोऽपि यज्ञाः सप्तर्षिसिद्धाः सुकृतानभिज्ञाः विज्ञापयन्तः सततं हि काले स तीर्थराजो जयति प्रयागः। सितासिते यत्र तरङ्गचामरे नद्यौ विभाते मुनिभानुकन्यके लीलात पत्रं बट एव साक्षात् स तीर्थराजो जयति प्रयागः। तीर्थराजप्रयागस्य माहात्म्यं कथयिष्यतः शृण्वतः सततं भक्त्या वाञ्छितं फलमाप्नुयात्। श्रीमत्स्यपुराणे प्रयागराज माहात्म्याष्टकम् अर्पणमस्तु। ओम्।